अवतीर्णश्च कालट्यां केदारेऽन्तर्हितश्च यः चतुष्पीठप्रतिष्ठाता जयताच्छङ्करो गुरुः। सर्वासां भाषाणां जनन्याः सर्वोत्कृष्टायाः अद्वितीयायाः संस्कृतभाषायाः भारतदेशे विदेशेषु च विशेषतः प्रचारार्थं महान्तं परिश्रमं विदधाना संस्कृतभारती संस्था विराजते। अनया संस्थया भारतदेशे विदेशेषु च यत्र यत्र संस्कृत अभ्यासेच्छवः जनाः सन्ति, संस्कृतानुरागिणश्च जनाः सन्ति, तेषां सर्वेषामपि उपकारार्थं महान् परिश्रमः क्रियमाणः वर्तते। आबालवृद्धं सर्वैरपि संस्कृतभाषायाः अभ्यासः कर्तव्यः। सर्वेपि संस्कृतभाषया भाषेरन् इति इमं महान्तम् आशयं सङ्कल्पञ्च मनसि निधाय प्रवर्तमाना इयं संस्था सर्वेषाम् आस्तिकसज्जनानां संस्कृतानुरागिणां सज्जनानाम् अत्यन्तं प्रीतिभाजनभूता वर्तते। अधुना च विशेषतः अस्मद्भारतदेशस्य राजधानी महानगरे देहल्यां बहुवित्तव्ययायास साध्यं संस्कृतभाषायाः स्वीयम् एकं भवनं निर्माय पवित्रेऽस्मिन् अक्षयतृतीया दिवसे सुमुहूर्ते भवनस्यास्य उद्घाटनं क्रियमाणमस्तीति महतः प्रमोदस्य स्थानम्। एवं रीत्या इयं संस्था संस्कृतभारती संस्था विशेषतः प्रवर्धमाना वर्तते इति महतः प्रमोदस्य स्थानम्। अधुना च अयं कार्यक्रमः उद्घाटनमहोत्सवकार्यक्रमः अधुना प्रचलति। अत्र च बहवः संस्कृतबद्धादराः सज्जनाः उपस्थिताः सन्ति। तत्रापि विशेषतः अत्र राष्ट्रीयस्वयंसेवकसङ्घस्य मोहनभागवतवर्याः अत्र उपस्थिताः सन्ति इति महतः प्रमोदस्य स्थानम्। अस्मिंश्च कार्ये विशेषतः अस्माकं आशीर्वादान् अपेक्ष्य अस्याः संस्कृतभाषायाः कार्यकर्तारः शृङ्गेरीं प्रति आगत्य अस्य भवनस्य निर्माणकार्यम् अधुना प्रवर्तमानम् उद्घाटनमहोत्सवञ्च अधिकृत्य नानाविधान् विषयान् निवेद्य एतदर्थम् आशीर्वादान् प्रार्थयन्त ततश्च अस्मिन् सन्दर्भे वयं नारायणस्मरणपूर्वकं सर्वेषामपि भूयांसि श्रेयांसि भवन्तु इति आशास्महे। विशेषतः एतद्भवनं संस्कृतभाषायाः इतोपि अधिकतया प्रचारार्थं निर्माय अस्य भवनस्य प्रणवः इति नाम कृतमस्ति इति महतः प्रमोदस्य स्थानं। यतोहि प्रणवो नाम सर्वेषां वेदानां सारभूतः वर्तते। स्वतः भगवतैव गीतायाम् उक्तमस्ति प्रणवः सर्ववेदेषु इति। सर्ववेदसारभूतः ओङ्कारः अहमेव इति स्वयं भगवान् अवोचत्। अतः तादृशस्य ओङ्कारस्य यस्मिंश्च ओङ्कारे अद्वितीयं परतत्त्वं निगूढतया वर्तते तादृशः ओङ्कारः अत्र विशेषतः नाम्ना स्वीकृतः वर्तते। अस्य च भवनस्य प्रणवः इति नाम कृतं वर्तते इति महतः प्रमोदस्य स्थानं। तथा च अस्मिन् प्रणव नाम्नि भवने आगामिकाले इतोपि अधिकतया
संस्कृतभाषायाः प्रचारः विशेषतः भवतु। इतोपि संस्कृतभाषा वर्धतां। संस्कृतभाषया यं संस्कारं वयं प्राप्नुमः तादृशसंस्कारः सर्वत्र व्याप्नोतु। सर्वेष्वपि जनेषु दैवी सम्पत् समभिवर्धतां। वर्धताञ्च अयं भारतदेशः सर्वोत्कृष्टतया अयं भारतदेशः इतोपि अधिकतया वर्धताम् इति वयम् अस्मिन् सन्दर्भे आशास्महे। दक्षिणाम्नाय शृङ्गेरी शारदापीठस्य वर्तमानकाले अधिपतयः परमपूज्याः अस्मद्गुरुचरणाः जगद्गुरु श्री श्री भारतीतीर्थमहास्वामिनः विराजन्ते। तेषाञ्च परमानुग्रहेण तदिदं सर्वमपि कार्यं विशेषतः प्रवर्तताम्। अत्र महान्तः जनाः उपस्थिताः सन्ति। तेषां सर्वेषामपि भूयांसि श्रेयांसि भवन्तु। अत्र आगताः महान्तो जनाः संस्कृतभाषायाः कार्यकर्तारः संस्कृत अनुरागिणश्च जनाः सर्वेपि भूयांसि श्रेयांसि प्राप्नुवन्तु इति अस्मिन् सन्दर्भे वयम् आशास्महे।